नमो नमः। नत्वा सरस्वतीं देवीं शुद्धां मुरण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ संज्ञाप्रकरणम्। ऐ उण ऋ ऋक ए ओं ऐ औच हय वरट लण इयमंगण नम झभई गढ़ दस जब गढ़ दस खप चटत चटतब कपय सर हल इति माहेश्वराणि सूत्राण्यादि संज्ञार्थानि येषामन्त्या इतः हकारादिसुकार उच्चारणार्थः हलण मध्ये श्रुतिसंज्ञकः हलन्त्यम् उपदेशे अन्त्यं हलित् स्यात् उपदेश आद्योच्चारणं सूत्रे सुदृष्टं पदं सूत्रान्तरादनुवर्तनीयं सर्वत्र अदर्शनं लोपः प्रसक्तस्य दर्शनं लोपसंज्ञं स्यात् तस्य लोपः तस्येतो लोपः स्यात् अणाद्योऽणाद्यर्थः आदिनन्तेन सहेता अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात् यथाणिति आ इ उ वर्णानां संज्ञा एव मचाल अलित्यादयः उकालो झर्षु दीर्घपुलतः ऊश्च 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 वहवां काज इव कालो यस्य सोचकर्माधार सुदीर्घपुलुत संज्ञा स्यात् सा प्रत्येकमुदात्तादिभेदेन त्रिधा उच्चैरुदात्तः नीचैरुदात्तः समाहारा स्वरितः सा नवविधेषु प्रत्येकमनुनासिकत्वादनुनासिकत्वाभ्यां द्विधा मुखनासिका वचनोनुनासिकः मुख सहित नासिकयोच्चार्यमाणो वर्णोनुनासिक संज्ञा स्यात् तदित्थम् आ इ ऊरि एषां वर्णानां प्रत्येकम् अष्टादश भेदाः लृ वर्णस्य द्वादश तस्य दीर्घाभावात् एकामपि द्वादश तेषां ह्रस्वाभावात् तुल्यस्य प्रयत्नं सवर्णं तालवादिस्थानाभ्यन्तरप्रत्नश्चेते तद्द्वयं यक्षेण तुल्यं तन्मिथः स्ववर्णसंज्ञं स्यात् ऋ वर्णयो मिथा सा वर्ण्यं वाच्यम् अकुः विसर्जनीयानां कण्ठः इचुयसानां तालु ऋटुरसाणां मूर्धा लृटुरसानां दन्तः उपपदमानीयानां मोष्टौ यमङ्गरणानां नासिका च एदैतो कण्ठतालु ओदौतो कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूल्यस्य जिह्वामूलं नासिकानुस्वारस्य इत्नो द्विधा आभ्यन्तरो बाह्यश्च खाद्यः पञ्चधा स्पृष्टे सद् विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् ईषत् स्पृष्टवन्तः स्थानाम् ईषत् विवृतमूषणां विवृतं स्वराणां ह्रस्वस्य वर्णस्य प्रयोगे संवृतं प्रक्रिया दशायां तु विवृतमेव बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राण उदात्तोनुदात्तः श्वेते चेति खरो विवारः श्वास अघोषाश्च हता संवारा नादा घोषाश्च वर्गाणां प्रथम तृतीय पंचमः षड्प्राणः वर्गाणां द्वितीय चतुर्थः षोडश महाप्राणः कादयो मावसानः स्पर्शाण्यणोऽन्तस्थः सलूष्माणः अचः स्वरः आका आखा इति कखाभ्यां प्राकर्दविसर्गसदृशो जिह्वामूल्यः आपा आफा इति पफाभ्यां प्राकर्दविसर्गसदृश उपपदमानीयः अंग अह इत्यचः परानुस्वारविसर्गौ अनुदितसवर्णस्य च प्रत्ययः प्रतीयते उपधीयत इति प्रत्ययः अवधीयमानो अनुदितसवर्णसंज्ञा स्यात् अत्रैवाणपरेण रकारेण कुचु टु टुपु एते उदितः तदेवम् आ इत्यष्टादशानां संज्ञा तथैकारो कारौ इकारस्त्रिंशता एवं ऋकारोऽपि एषो द्वादशानाम् अनुनासिकानुनासिकभेदेन यवलादुधा तेन अनुनासिकास्तेर्योर्द्वयोः संज्ञाः परासन्निकर्षा संहिता वर्णानामतिसहिता सन्निधिसहिता संज्ञा स्यात् हलोन्तरा संयोगः आदिभिरव्यवहिता हला संयोग संज्ञा स्युः सुप्तिङन्तं पदं सुबन्तं दिगन्तं च पत्संज्ञं स्यात् अर्थात् संधिः इको यणचि इका स्थाने यक्षादति संहितायां विषये सुधि उपास्य इति स्थिते दशमीनिति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यं स्थाने अन्तरतमः प्रसंगे सदृशम् आदेशः स्यात् सुधाया उपास्य इति जाते कनच अचा परस्यरो द्वैवाष्टो नातुचि कृतिधकारस्त्वेन सुधाधाया उपास्य इति जाते जलां जस झसि स्पृष्टम् इति पूर्वधकारस्य धकारः संयोगान्तस्य लोपः संयोगान्तं यत् परं तदं तस्य लोपः स्यात् अलोन्त्यस्य षष्ठी निर्दिष्टो अन्तस्य आदेशः स्यात् इति अलोपे प्राप्तिः प्रतिषेधो वाच्यः शुद्ध्युपास्यः मध्वरिः धात्रांशः लाकृतिः एचो यवा यावः
एता क्रमादय अव आय आव एते स्मृति यथा संख्यमनुदेशः समानां संबंधी विधिर् यथा संख्यम स्यात् हरये विषणवे नायका पावकः वान्तो इहि प्रत्यये यकारादौ प्रत्यये परे ओदौ तोरो आव एतौ स्तः कव्यं नाभ्यम् अधुपरिमाणे च गव्युतिः कदेङ्गुणः अत एं च गुणसंज्ञा स्यात् सपरस्तत्कालस्य कः परो यस्मात् च तात्परश्च सारिमाणसमकालस्यैव संज्ञा स्यात् आद्मुणः कवर्णादति परे पूर्वपरियोगे गुण आदेशः स्यात् उपेन्द्रः गङ्गोदकम् उपदेशे जन्नासिकित उपदेशे नासिकोदित संज्ञास्याः प्रतिज्ञां नासिक्याः पाणिनीयाः लसुतिष्ठावर्णेन सहोच्चार्यमाणो रेफो रलयो संज्ञः पूरणरपरः रि इति त्रिंशतः संज्ञे उक्तं ततस्थाने योऽसारपरः सन्नेव प्रवर्तते सुनिधीतवल्कारः लोपासाकल्यस्य कवर्णपूर्वयोः पदान्तयोर्वयोः लोपोवाचि परे पूर्वत्र सिद्धं कपालसप्ताध्यायं प्रति त्रिपादसिद्धा त्रिपाद्यामपि पूर्वं प्रतिपरं शास्त्रं सिद्धं हरैः विष्णविः वृद्धिनादै च कादै च वृद्धिसंज्ञा स्यात् वृद्धिरेचि आदेश परे वृद्धिरेकादेशः स्यात् गुणापवादः कृष्णैकत्वं गङ्गोघः देवैश्वर्यं कृष्णोत्कण्ठ्यं प्रत्ययधत्युत्सु अवर्णादे जाद्योरत्ययधत्योरूढश्च परे वृद्धिरेकादेशः स्यात् उपैति उपैधते पृष्ठौहः यजाद्यो किम् उपेतः मा भवां प्रेरिधत् अच्छादु इन्द्रियमुपसंख्यानम् अच्छौहिडीसेनः प्रादुहोधोढेशैषेषु प्रौढः प्रौढिः रेसः प्रेस्यः हृदयजा तृतीया समासे सुखेन धृतः सुखार्थः तृतीयेति किं परमर्थः प्रवत्सतर्गम्बलवस्नार्दशानां निर्णे कारणं वत्सतराणम् इत्यादिः उपसर्गः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञा स्युः प्रा परा अप सम अनु आवनि सनिरदु सदुर वि आंग्नि अधि अपि अतिसु उत अभि प्रति परि उप एते प्रादयः भुवादयो धातवः क्रियावाचिनो भुवादयो धातु संज्ञासु उपसर्गादि धातौ अवर्णान्तादुपसर्गाधिकारादौ धातौ परे वृद्धिरेकादेशः स्यात् प्रारच्छति एकपररूपम् अनुपसर्गादेङ्गादौ धातौ पररूपमेकादेशः स्यात् एंगा पदान्तादति पदान्तादेङ्गोति परे पूर्वरूपमेकादेशः स्यात् अचोन्त्यादति अचां मध्ये योन्तासा आदिद्यस्य तट्टि संज्ञं स्यात् सकन्ध्वादिषु पररूपं वाच्यं तच्चिते सकन्धु करकन्धु बनीसः आकृतिगणोऽयं मार्तण्डाः ओमाङ्गोष्या ओम यह सात परे पर रूप में का रेशा स्यात् शिवाय नमः शिवेहि अंकादिवच्च योयमेकादेशः सा पूर्वस्यान्त्वत्परस्य दिवस् शिवेहि आकाशवर्णे दीर्घः आकाशवर्णे परे पूर्व रूप पर आकाशवर्णे दीर्घः आकाशवर्णे परे पूर्व रूप दीर्घ एकादेशः स्यात् उदैत्यारिः श्रीसः विष्णुदयः उत्तरीकारः एङ्गा पदान्तादति पदान्तादेङ्गोति परे पूर्व रूप एकादेशः स्यात् हरेव विष्णोः सर्वत्र निवासा गो लोके वेदे ते चेङ्गन्तस्य गोरतिव प्रकृतिभावः पदान्ते गोग्रं पदान्ते किं कवि इन्द्रे च सर्वत्र भाषा गो लोके वेदे चेङ्गन्तस्य गोरतिव प्रतिभावः पदान्ते गोग्रं एङ्गन्तस्य किं चित्रोग्रं पदान्ते किं गोः अनेकांशित सर्वस्य इति प्राप्ते खनिच्च खनिदिले कालभ्यन्तस्यैव स्यात् अवगस्फोटायनस्य पदान्ते एङ्गन्तस्य गौरवं वाचि गवाग्रं गोग्रं पदान्ते किं गवि इंद्रे च गौरवं स्यादिन्द्रे गवेन्द्रः धूराधूते च दूरात् संबोधने वाक्यष्टे पुलुतो वः पुलुत्पद्गृहात् नित्यम् एते प्रत्ययास्यु आगच्छ किस्व अत्र गोश्चरति ईदुदे द्विवचनं प्रगृह्यम् ईदुदे दन्तं द्विवचनं प्रगृह्यं स्यात् हरि एकौ विष्णु इवौ गंगे अमु अर्थो मार्ग अस्मात् पराविधूतो प्रज्ञो स्तः अमि ईशाः रामकुशलावमु असाते मात्किम् अमुखेत्र चादयो सप्तमे अद्रव्यार्थश्चादयो निपाताः स्युः प्रादयः एतेपि तथा निपात एका जनांग एको निपात आंगर्जा प्रज्ञा स्यात् इ इंद्रा उ उमेशा वाक्य स्मरणयोर्निति आ एवं नु मन्यसे आ एवं कृत तत्र अन्यत नितः आ इ दुस्मरणम् ओस्मरणम् ओत
ओदन्तो निपातः प्रज्ञा स्यात् अहो ईशाः सम्बुद्धौ साकल्यस्येतावनार्थे सम्बुद्धिनिमित्तकोकार वा प्रज्ञो वेदिके इतो परे विफलो इति विफलमिति मय उङो वा मया परस्य उङो वाचि किमुक्तं एको स्मरणे साकल्यस्य हरस्वस्य पदान्ता एको हरस्वा वा स्यु स्मरणे चिं हरसुविधि समर्थान् स्वरसन्धि चक्र अचक्र यत्र पदान्ता इति किं गौर्यौ अचौराभ्यां द्वे अचः पराभ्यां द्वे फकाराभ्यां परस्योरो द्वे वा स्था गौर्यौ न समासे वा प्रस्वः ऋत्यकः ऋतिभरे अकः प्राग्मध्वा ब्रह्मणसि ब्रह्मार्षि पदान्ते किमारच्छत इति अथा सन्धिः अथ हल सन्धिः इष्टो सकारता वर्गयो सकार च वर्गाभ्यां योगे सकार च वर्गो स्तः रामस्येते रामश्चिनोति सच्चिसार्गिञ्जय सात परस्ता वर्गस्य चुत्वं न स्यात् विष्णः प्रश्नः इष्टो न योगे इष्टु स्यात् रामषष्ठया रामष्टीक्ते पेष्टा टिका चक्रेन्दौगसे कना पदान्ताट्टोर्ना पदान्ताट्टा वर्गात् प्रश्ननामः इष्टो न स्यात् फर्सन्ता सर्ते पदान्तात् किमिट्टे टोष्टिं सर्पिष्टमम् अनाम्नवति नगरी रामिति वाच्यं शरणवति शरणगर्यः तोसी कना इष्टोत्तम सत्षष्ठः जलाञ्जसो अन्ते पदान्ते जलाञ्जसः स्युवागीसः कयरो नुवास्को वा कया पदान्तस्य नुवास्के परं नुवासो वा स्यात् एतन्मुरारिः प्रत्यये भाषायां नित्यं तन्मात्रं चिन्मयं तोरली तावर्गस्य लकारे परे परसवर्णः तल्लयः विद्वान् निखन्नस्यान्नाच्छोलः उदास्तम्भो पूर्वस्य उदास्तम्भो परे पुरुषवर्णः समादित्युत्तरस्य पंचमे निर्देशेन क्रियमाणं कायो वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् आदेः परस्य यद्विहितं ततस्यादेः बोध्यम् इति तस्यतः सजरोधिर्सवर्णे खला परस्य जरो वा लोपः सवर्णे झरि खरिजलान्तरासि उत्युदोदस्यता उत्थानम् उत्तम फलम् जयो नितरस्यां जया परस्य हस्य वा पुरुषवर्णः नादस्य घोषस्य संहारस्य महाप्राणस्य तादृशो वा चतुर्था वा घरिः षष्ठोटी जया परस्य षष्ठो वा अडितत्सिव इत्येतदस्वेन कार्ये कृते खर्चेति जकारस्य तकारा तच्छिवा तत्शिवः तत्त्वमिति वाच्यं तच्छलोकेन होनुस्वारः मान्तस्य पदस्यानुस्वारो हरिं वन्दे नश्चापदान्तः झलि नस्य मस्य च पदान्तस्य झल्यनुस्वारः यशांसि याक्तेन सहिते झलि किं मन्यते अनुस्वारस्य परसवर्णः स्पष्टं शान्तः वा पदान्तस्य त्वं करोसि तं करोसि मोराय समः क्वौ किमन्ते राजतौ परे सममस्य मा एव स्यात् सम्राट् हे मपरे वा मपरे हकारे परे मस्य मो वा किं हम लयति यवल परे यवला वा किं ह्यः किं ह्यः किं हवलयति किं हवलयति किं हलादयति किं हलादयति कन्नपरे नः कन्नपरे आकारे मस्य मो वा किं हन्ते किं हन्ते आद्यन्तौ टकितौ तितकितौ यस्योक्तौ तस्य कर्मादाद्यन्ता वैभवो स्तः कन्नडो कुक्तुसरि वायुस्ता च द्वितीया सरि पोष्टकसादेरिति वाच्यं प्राङ्खषष्ठः प्राङ्गषष्ठः प्राङ्गषष्ठः सुगणठषष्ठः सुगणठषष्ठः सुगणषष्ठः ढासि ढुट् दात् परसस्य दुर्लभः षट्सन्तः नस्य स्नान्तात् परसस्य दुर्लभः स्वनसः संसः शीतुक् पदान्तस्य नस्य परे तुग्वः सै शम्भुः नमो हरस्वादच निमुख नित्यं हरस्वात् परो योनं तदन्तं यत्पदं तस्मात् परस्याच नमुत प्रत्यङ्गात्मा सुगणशीर्षा सन्नुचितः समासुटी समोरुसुटी अत्रानुनासिका पूर्वस्य तु वा अत्र रूपप्रकरणे रो पूर्वस्यानुनासिको वा सुन्नासिकात् परनुस्वारः अनुनासिकं विहाय रो पूर्वस्मात् परनुस्वारागमः खर्वसानयो विसर्जनीयः खरि अवसाने च पदान्तस्य रेफस्य विसर्गः सम्भूमुखानां स्ववक्तव्यः संसत्कर्तः पुमाखय्यं करे अम्परेखै पुमोरुः पुंसकोकिलः पुंसकोकिलः कृतशब्दप्रश्नान् कम्परे च विनान्तस्य पदक्षरुः न तु प्रशान्त शब्दस्य प्रसाजनीयः सः करिचक्रिन् त्रायसु अप्रशान्त किं प्रशान्त नोति पदस्येति किं हन्ति नृन्ते नृन्त्यस्य रुर्वापे पुः आका आपौ च का वर्गे पा वर्गे च विसर्गस्य आका आपौ स्था च विसर्गः नृन् अह पाहि
नृन् पाहि नृन् आपाहि नृन् पाहि नृन् पाहि तस्य परमामेडितं द्विरूपस्य परमामेडितं स्यात् गानामेडिते गानकारस्वरूः स्यादामेडिते कांस्कान् कांस्कान् छेचा खरस्वस्य छेतु शिवच्छायः पदान्ताद्वा दीर्घः पदान्तात् छेतुः वा लक्ष्मीच्छाया लक्ष्मीच्छायः इति हल् सन्धिः। अथ विसर्गसन्धिः विसर्जनीयस्यः करिचक्रित्रायस्व विसर्जनीयस्यः करिविष्णुस्त्राता वा सरि सर विसर्गस्य विसर्गो वः हरिसेते हरिस्लेते सज्जसोरु पदान्तस्य सस्य रुः स्यात् अतो रोटपुल्ताद् पुल्ते अपुल्तादत्मः परस्य रोरुः स्यात् पुल्तेति सेवोर्च्यः खसिजा तथा शिवो वन्द्यः भो भगो अगो आपूर्वस्य यस्नि लोपः स्याद्धलि भो देवा भगो नमस्ते अघो याहि रोः सुपि आन्यो रेफादेशो न तु सुपि अहरः अहर्गणः रोरि रेफस्य रेफे परे लोपः ढ्रलोपे पूर्वस्य दीर्घोणः ढरे पयो लोपनिमित्तयोः पूर्वस्याडो दीर्घः पुनरन्ते हरिरम्यः शम्भुरास्ते अणाग्यं तृढा वृढा मनः इत्यत्र ऋत्वे कृते हरिचेतुत्वे रोरिति लोपे च प्राप्ते विप्रतिषेधे परं कार्यं तुल्यबलविरोधे परं कार्यं स्यात् इति लोपे प्राप्ते पूर्वत्र सिद्धमिति रोहितस्य सिद्धत्वादुत्तमेव मनोरथः एतत्ततो श्लोपकोर्णे समासे हलि अककार्योर्या तत्तदोर्यः सुष्ठस्य लोपो हलि न तु नै समासे एष विष्णुः सा शम्भुः अको किम् एष्मो रुद्रः तदै समासे किम् असा शिवः हलि किम् एषोत्र सोचिलोपे चेत् पात् पूर्णं स इत्यस्य सोर्लोपास्त्यादति पादस्य लोपे सत्येव पूरे सीमां विदधि प्रकृतिं सैषदा सती रामः इति पञ्चसन्धिः।